तथा सर्वान् आकर्षति। कथया आकृष्टा अहमपि एकां कथां वक्तुम् इच्छामि। अज्ञातस्य विषये विश्वासः न उचितः इति कथायाः नाम। एकस्मिन् अरण्ये एकः महान् वृक्षः अस्ति। तस्य वृक्षस्य कोटरे जरद्गवो नाम गृध्रः निवसति। सः गृध्रः वार्धक्यकारणेन आहारार्थं बहिर्गन्तुम् असमर्थः। अतः तत्रत्याः अन्ये पक्षिणः तस्मै आहारं प्रयच्छन्ति। तेन असौ जीवति। यदा पक्षिणः दिवा आहारार्थं दूरं गच्छन्ति तदा गृध्रः तेषां शावकानां रक्षणं करोति। एकदा कश्चित् मार्जारः पक्षिशावकान् भक्षयितुं तत्रागच्छति। तं मार्जारं दृष्ट्वा शकुनिशावकाः भयेन कोलाहलं कुर्वन्ति। तदा जरद्गवः वदति, कोऽयमायाति इति। गृध्रम् अवलोक्य मार्जारः भीतः सन् गृध्रम् उपसृत्य वदति, आर्या त्वां प्रणमामि। गृध्रः पृच्छति, त्वं कः, किमर्थम् आगतोऽसि, दूरम् अपसर इति। तदा मार्जारः वदति, अहं गङ्गातीरनिवासी मार्जारः अस्मि। चान्द्रायणादिव्रतम् अनुतिष्ठामि। भवान् धर्मज्ञः इति सर्वे पक्षिणः पुनः पुनः कथयन्ति। भवान् ज्येष्ठः अस्ति, अतः भवतः सकाशात् धर्मं श्रोतुम् अत्रागतः अस्मि। गृध्रः वदति, मार्जारः मांसभक्षकः, अत्र पक्षिशावकाश्च वसन्ति, अतः अत्र ते वासः न युक्तः इति। पुनः मार्जारः वदति, गृध्रराजा, मया धर्मशास्त्राणि अधीतानि। अहिंसा परमो धर्मः इति तत्त्वतः अहं जानामि। उदरं सस्येनापि पूर्यते इति। एवं विश्वासम् उत्पाद्य सः मार्जारः तरुकोटरे निवसति। गच्छता कालेन पक्षिशावकाः विरलाः जायन्ते। तेन कारणेन दुःखिताः पक्षिणः शिशुघातिनं शोधयितुं प्रवर्तन्ते। एतं विषयं ज्ञात्वा सः मार्जारः ततः पलायते। जरद्गवस्य कोटरे अस्थिशकलानि दृष्ट्वा एषः जरद्गवः एव अस्माकं शिशून् खादितवान् इति सर्वे पक्षिणः निर्धारयन्ति। तं वृद्धं गृध्रं कोपात् मारयन्ति च। अत एव उच्यते, अज्ञातकुलशीलस्य वासो देयो न कस्यचित्। मार्जारस्य हि दोषेण हतो गृध्रो जरद्गवः इति। धन्यवादः।